पुंडरीकाक्षाय नमः। श्रीमन्नाथमुनये नमः। श्रीमते सठगोपाय नमः। श्रीमते विश्वक्सेनाय नमः। श्रियै नमः। श्रीधराय नमः। ओम नमो वेंकटेशाय श्री पद्मावत्यै नमः। श्रीशेष पक्षीश्वर पद्मगर्भ सेनेशमुक्षान् प्रतिबोधयन्तां श्रीपाञ्चरात्र आगम शास्त्रमाद्यं विष्णुं सदाहं शरणं प्रपद्ये। दर्भेश्वासेनः दर्भान्धार्यमाण पवित्र प्राणानायं या मुक्कु मूसुकोंडि ఒకసారి ఓం భోః ఓం భవః వకం సవః ఓం మహః ఓం జలః ఓం తపః ఓం సత్యం ఓం తత్సవితుః వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ మా భూజ్యోతిరసః అమృతం బ్రహ్మ భూర్భువస్సు వరోం వదిలేయండి। శ్రీ గోవింద గోవింద గోవిందాయ నమః। महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलिजुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरप्रदेशे कृष्णा कावेरी मध्यदेशे आदिवराह क्षेत्रे सुवर्णमुखरी नदी समीपे तिरुसुख ग्रामे पद्मावती नायिक्याः सन्निधौ भगवत् भागवत आचार्य सन्निधौ अस्मिन् वर्तमान व्यवहारिक चांद्रमाणेन प्रभवादि षष्ठी संवत्सराणां मध्ये श्री पराभव नाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे पाड्यम्याम् उत्तराभाद्र नक्षत्र युक्त वासरः वासरस्तु बृहस्पतिवासर युक्तायां शुभ नक्षत्र शुभयोग शुभकर्ण एवं गुण सकल विशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्रीमान् गोत्रोद्भवस्य नामधेयस्य नक्षत्रोद्भवस्य మీ గోత్రం పేరు నక్షత్రం మనస్సులో స్మరించుకోండి। చెప్పండి। మమ కుటుంబస్య క్షేమః స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मम गृहे सर्वमंगल कार्याणि अनुकूल सिद्ध्यर्थं मम गृहे सकल शोक शत्रु निवारण सिद्ध्यर्थं मम गृहे सकल भूत प्रेत पिशाची बाधा निवृत्ति सिद्ध्यर्थं मम गृहे सकल विषहरण निवारण सिद्ध्यर्थं मम गृहे सकल संपत्कर सिद्ध्यर्थं मम गृहे सकल विद्या प्राप्ति द्वारा अखंड ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं श्री पद्मावती नायिक्याः सन्निधौ श्रीपाञ्चरात्र आगमोक्त श्री विष्णु पद्म कपिंजल संहितोक्त प्रकारेण प्रातःकाल आराधना अनंतरं कल्याण
మహోత్సవం ఆచార్య ముఖేన కరిష్యే. ప్రథమతః నిర్విఘ్న పరిసమాప్తి అవాప్తి సిద్ధ్యర్థం విశ్వక్సేన ఆరాధనం కరిష్యే. తతః స్థలశుద్ధ్యర్థం దేహశుద్ధ్యర్థం ఆత్మశుద్ధ్యర్థం ద్రవ్యశుద్ధ్యర్థం శుద్ధ్యర్థ శుద్ధ్యర్థం శుద్ధే పుణ్యాః వచనం కరిష్యే. తదంగత్వేన కన్యాదాన మహోత్సవం ఆచార్య ముఖేన కరిష్యే ఇది సంకల్ప్య. మీరందరూ కూడా అమ్మవారిని ప్రార్థన చేయండి. కళ్యాణోత్సవంలో ప్రార్థన చేసుకోండి.
अपमानस्तु वर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीता बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्पगं सपूतमश्नाति स्वदितं वातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूतकं पावमानी स्वस्य यनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्य यनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। एव भवति अधिदेवन इत्यधिदेवने जुहोति अधिदेवन इत्यधिदेवने एव अस्मै सजातानिति स जातान् अवेति रुन्धे एते एनम् अवरुद्ध इत्यवरुद्धः उपेति तिष्ठन्ते ए रथमुख इति रथमुखे ओजस्कामस्येत्योजः कामस्य होतव्याः ओजः वै राष्ट्रभृत इति राष्ट्रभृतः ओजः रथः ओजसा एव अस्मै ओजः अवेति रुन्धे ए ओजस्वी एव भवति यः राष्ट्रात् अपभूत इत्यपभूतः स्यात् तस्मै होतव्याः यावन्तः अस्य रथाः स्युः तान् ब्रूयात् युन्ध्वम् इति राष्ट्रम् एव अस्मै युनक्ति आहुतय इत्याहुतयः वै एतस्य अक्लुप्ताः यस्य राष्ट्रं न कल्पते स्वरथस्येति स्वरथस्य दक्षिणं चक्रं प्रवृह्येति प्रावृह्य नाडीम् अभीति जुहुयात् आहुतिरित्याहुतिः एव अस्य कल्पयति ताः अस्य कल्पमानाः राष्ट्रम् अन्विति कल्पते ए संग्राम इति संग्रामे संयत्त इति संयत्ते ए होतव्याः
राष्ट्रं वै राष्ट्रभृत इति राष्ट्रभृतः राष्ट्रे खलु वै एते व्यायच्छन्त इति आयच्छन्ते ये संग्राममिति संग्रामं संयन्तीति संयन्ति यस्य पूर्वस्य जुह्वति सः एव भवति जयति तं संग्राममिति संग्रामं मान्धुकः इद्मः भवति अंगाराः एव प्रतिवेष्टमाना इति प्रतिवेष्टमानाः अमित्राणाम् अस्या सेनां प्रतीति वेष्टयन्ति यः उन्माद्येदित्युत्माद्येत तस्मै होतव्याः गन्धर्वाप्सरस इति गन्धर्वा अप्सरसः वै एतम् उदिति मादयन्ति यः उन्माद्यतीत्युत्माद्यति एते खलु वै गन्धर्वाप्सरस इति गन्धर्वा अप्सरसः यत् राष्ट्रभृत इति राष्ट्रभृतः तस्मै स्वाहा ताभ्यः स्वाहा इति जुहोति तेन एव एनान् शमयति नय्यग्रोधः औदुम्बरः अश्वत्थः प्लाक्षः इति इद्मः भवति एते वै गन्धर्वाप्सरसामिति गन्धर्वा अप्सरसां गृहाः स्वे एव एनान् आयतन इत्या आयतने शमयति अभिचरतेत्यभिचरत प्रतिलोममिति प्रतिलोमं होतव्याः प्राणानिति प्राणान् एव अस्या प्रतीचः प्रतीति यौति तं ततः येन केन च स्तृणुते सकृत इति स्वकृते इरिणे जुहोति प्रदर इति प्रदरे वा एतत् वै अस्यै निरृति गृहीतमिति निरृति गृहीतम् निरृति गृहीत इति निरृति गृहीते एव एनं निरृत्येति निहृत्य आग्राहयति यत् वाचः क्रूरम् तेन वषट् करोति वाचः एव एनं क्रूरेण प्रेति पृच्छति ताजक आर्तिम् एति ऋच्छति यस्य कामयेत अन्नाद्यमित्यन्न अद्यम् एति ददीया इति तस्य सभायाम् उत्तान इत्युत्तानः निपद्येति निपद्य भुवनस्य पते इति तृणानि समिति गृह्णीयात् प्रजापतिरिति प्रजापतिः वै भुवनस्य पतिः प्रजापतिनेति प्रजापतिना एव अस्य अन्नाद्यमित्यन्न अद्यम् एति दत्ते इदम् अहम् अमुष्य आमुष्यायनस्य अन्नाद्यमित्यन्न अद्यम् हरामि इति आह अन्नाद्यमित्यन्न अद्यम् एव अस्य हरति षट्भिरिति षट्भिः हरति षट् वै ऋतवः प्रजापतिनेति प्रजापतिना एव अस्य अन्नाद्यमित्यन्न अद्यम् आदायेत्य आदाय ऋतवः अस्मै अनुप्रेति यच्छन्ति यः ज्येष्ठबन्धुरिति ज्येष्ठबन्धुः अपभूत इत्यपभूतः स्यात् तं स्थले अवसायेत्यवसाय्य ब्रह्मोदनमिति ब्रह्म ओदनं चतुःशरावमिति चतुः शरावं पक्त्वा तस्मै होतव्याः वर्ष्मा वै राष्ट्रभृत इति राष्ट्रभृतः वर्ष्मा स्थलं वर्ष्मणा एव एनं वर्ष्मा समानानां गमयति चतुःशराव इति चतुः शरावः भवति दिक्षु एव प्रतीति तिष्ठति क्षीरे भवति रुचम् एव अस्मिन् दधाति उदिति हरति श्रुतत्वायेति श्रुतात्वाय सर्पिष्वान् भवति मेध्यत्वायेति मेध्यात्वाय चत्वारः आरुषेयाः प्रेति अश्न्यन्ति दिशाम् एव ज्योतिषी जुहोति देविकाः निरति वपेत प्रजाकाम इति प्रजाकामः वै प्रजाकाम इति प्रजाकामः छन्दागंसि वै देविकाः छन्दागंसि इव खलु वै प्रजा इति प्रजाः छन्दोभिरिति छन्दःभिः एव अस्मै प्रजा इति प्रजाः प्रेति जनयति प्रथमं धातारं करोति मिथुनी एव तेन करोति अन्विति एव अस्मै
अनुमतिरित्यनुमतिः मन्यते राते राका प्रेति सिनी बाली जनयति प्रजास्विति प्रजासु एवा प्रजातास्विति प्रजातासु कुह्वा वाचं दधाति एताः एवा निरति वपेत पशुकाम इति पशुकामः छन्दागंसि वै देविकाः छन्दागंसि इव खलु वै पशवः छन्दोभिरिति छन्दःभिः एव अस्मै पशून् प्रेति जनयति प्रथमं धातारं करोति प्रेति एव तेन वापयति अन्विति एव अस्मै अनुमतिरित्यनुमतिः मन्यते राते राका प्रेति सिनी बाली जनयति पशून् एव प्रजातानिति प्रजातान् कुह्वा प्रतीति स्थापयति एताः एव निरति वपेत् ग्रामकाम इति ग्रामकामः छन्दागंसि वै देविकाः छन्दागंसि इव खलु वै ग्रामः छन्दोभिरिति छन्दःभिः एव अस्मै ग्रामम् अवेति रुन्धे मध्यतः धातारं करोति मध्यतः एव एनं ग्रामस्य दधाति एताः एव निरति वपेत् ज्योगामयावीति ज्योक आमयावी छन्दागंसि वै देविकाः छन्दागंसि खलु वै एतम् अभीति मन्यन्ते यस्य ज्योक आमयति छन्दोभिरिति छन्दःभिः एव एनम् अगदं करोति मध्यतः धातारं करोति मध्यतः वै एतस्य अक्लुप्तं यस्य ज्योक आमयति मध्यतः एव अस्य तेन कल्पयति एताः एव निरति वपेत् यं यज्ञः न उपनमेदित्युपनमेत् छन्दागंसि वै देविकाः छन्दागंसि खलु वै एतं न उपेति नमन्ति यं यज्ञः न उपनमतीत्युपनमति प्रथमं धातारं करोति मुखतः एव अस्मै छन्दागंसि दधाति उपेति एनं यज्ञः नमति एताः एव निरति वपेत् ईजानः छन्दागंसि वै देविकाः यातयामानीति यातयामानि इव खलु वै एतस्य छन्दागंसि यः ईजानः उत्तममित्युत्तमं धातारं करोति उपरिष्टात् एव अस्मै छन्दागंसि अयातयामानीत्ययातयामानि अवेति रुन्धे उपेति एनम् उत्तर इत्युत्तरः यज्ञः नमति एताः एव निरति वपेत् यं मेधा न उपनमेदित्युपनमेत् छन्दागंसि वै देविकाः छन्दागंसि खलु वै एतं न उपेति नमन्ति यं मेधा न उपनमतीत्युपनमति प्रथमं धातारं करोति मुखतः एव अस्मै छन्दागंसि दधाति उपेति एनं मेधा नमति एताः एव निरति वपेत् रुक्काम इति रुक्कामः छन्दागंसि वै देविकाः छन्दागंसि इव खलु वै रुक् छन्दोभिरिति छन्दःभिः एव अस्मिन् रुचं दधाति क्षीरे भवन्ति रुचम् एव अस्मिन् दधति मध्यतः धातारं करोति मध्यतः एव एनं रुचः दधाति गायत्री वै अनुमतिरित्यनुमतिः त्रिष्टुक् राका जगति सिनीबाली अनुष्टुबित्यनुस्तुप् गुहुः धाता वषट्कार इति वषट्कारः पूर्वपक्ष इति पूर्वपक्षः राका अपरपक्ष इत्यपरपक्षः गुहुः अमावास्येत्यमावास्य सिनीबाली पौर्णमासीति पौर्णमासी अनुमतिरित्यनुमतिः चन्द्रमाः धाता अष्टौ वसवः अष्टाक्षरेत्यष्टा अक्षरा गायत्री एकादश रुद्राः एकादशाक्षरेत्येकादश अक्षरा त्रिष्टुप् द्वादश आदित्याः द्वादशाक्षरेति द्वादश अक्षरा जगति प्रजापतिरिति प्रजापतिः अनुष्टुबित्यनुस्तुप् धाता
वषट्कार इति वषट्कारः एतत् वै देविकाः सर्वाणि च छन्दागुंसि सर्वाः च देवताः वषट्कार इति वषट्कारः ताः यत् सः सर्वाः निर्वपेदिति निःवपेत् ईश्वराः एनं प्रदः इति प्रादः द्वे इति प्रथमे इति निरुप्येति निःउप्य धातुः तृतीयं निरिति वपेत् तथो इति एव उत्तरे इत्युत्तरे निरिति वपेत् तथा एनं न प्रेति दहन्ति अथो इति यस्मै कामाय निरुप्यन्त इति निःउप्यन्त एतम् एव आभिः उपेति आप्नोति वास्तोः पते प्रतीति जानीहि अस्मान् स्वावेश इति सु आवेशः अनमीवः भवानः यत् त्वा ईमहे प्रतीति तत् नः जुषस्व शं नः एधि द्विपद इति द्विपदे शं चतुष्पद इति चतुःपदे वास्तोः पते षड्मया सगं सदेति संसदा ते सक्षीमहि रन्वया गातुमत्येति गातुमत्या आवह क्षेमे उत योगे वरं नः यूयं पात स्वस्तिभिरिति स्वस्तिभिः सदा नः यत् सायं प्रातरिति सायं प्रातः अग्निहोत्रमित्यग्निहोत्रं जुहोति आहुतिष्टका इत्याहुति इष्टकाः एवाताः उपेति धत्ते यजमानः अहोरात्राणीत्यहः रात्राणि वै एतस्य इष्टकाः यः आहिताग्निरित्याहिता अग्निः यत् सायं प्रातरिति सायं प्रातः जुहोति अहोरात्राणीत्यहः रात्राणि एव आप्त्वा इष्टकाः कृत्वा उपेति धत्ते दश समानत्र जुहोति दश अक्षरेति दश अक्षरा विराडिति विराट विराजमिति विराजम् एव आप्त्वा इष्टकां कृत्वा उपेति धत्ते अथो इति विराजीति विराजी एव यज्ञम् आप्नोति चित्यश्चित्य इति चित्यः चित्यः अस्या भवति तस्मात् यत्र दश उषित्वा प्रयातीति प्रायाति तत् यज्ञवास्त्विति यज्ञवास्तु अवास्तु एव तत् यत् ततः अर्वाचीनम् रुद्रः खलु वै वास्तोष्पतिरिति वास्तोः पतिः यत् अहुत्वा वास्तोष्पतीयमिति वास्तोः पतीयम् प्रयायादिति प्रायायात् रुद्रः एनं भूत्वा अग्निः अनुत्थायेत्यनु उत्थाय हन्यात् वास्तोष्पतीयमिति वास्तोः पतीयं जुहोति उभयम् एव अकः अपरिवर्गमित्यपरिवर्गम् एव एनं शमयति यत् एकया जुहुयात् दर्विहोममिति दर्विहोमं कुर्यात् पुरोनुवाक्यामिति पुरः अनुवाक्याम् अनुच्येत्यनु उच्य याज्यया जुहोति सदेवत्वायेति सदेवात्वाय यत् हुते आदध्यादित्या आदध्यात् रुद्रं गृहान् अन्वारोहयेदित्यनु आरोहयेत् यत् अवक्षाणानीत्यवक्षाणानि असंप्रक्षाप्येत्यसंप्रक्षाप्य प्रयायादिति प्रायायात् यथा यज्ञवेशसमिति यज्ञवेशसं वा आदहनमित्या आदहनं वा रुद्रः खलु वै वास्तोष्पतिरिति वास्तोः पतिः यत् अहुत्वा वास्तोष्पतीयमिति वास्तोः पतीयम् प्रयायादिति प्रायायात् रुद्रः एनं भूत्वा अग्निः अनुत्थायेत्यनु उत्थाय हन्यात् वास्तोष्पतीयमिति वास्तोः पतीयं जुहोति भागधेयेनेति भागाधेयेन एव एनं शमयति न आर्तिम् एति ऋच्छति यजमानः यत् युक्ते जुहुयात्
यथा प्रयात इति प्रायाते एवास्तौ आहुतिमित्याहुतिं जुहोति तादृक् एव तत् यत् अयुक्ते जुहुयात् यथा क्षेमे आहुतिमित्याहुतिं जुहोति तादृक् एव तत् अहुतम् अस्य वास्तोष्पतीयमिति वास्तोः पतीयं स्यात् दक्षिणः युक्तः भवति सव्यः अयुक्तः अथ वास्तोष्पतीयमिति वास्तोः पतीयं जुहोति उभयम् एव अकः अपरिवर्गमित्यपरिवर्गम् एव एनं शमयति यत् एकया जुहुयात् दर्भिहोममिति दर्भिहोमं कुर्यात् पुरोऽनुवाक्यामिति पुरः अनुवाक्याम् अनुच्येत्यनुउच्य याज्यया जुहोति सदेवत्वायेति सदेवत्वाय यत् हुते आदध्यादित्या आदध्यात् रुद्रं गृहान् अन्वारोहयेदित्यनु आरोहयेत् यत् अवक्षाणानीत्यवक्षाणानि असंप्रक्षाप्येत्यसंप्रक्षाप्य प्रयायादिति प्रायायात् यथा यज्ञवेशसमिति यज्ञवेशसं वा आदहनमित्या आदहनं वा तादृक् एव तत् अयं ते योनिः ऋत्विजः इति अरण्योः समारोहयतीति सम् आरोहयति एषः वै अग्नेः योनिः स्वे एव एनं योनौ समारोहयतीति सम् आरोहयति अथो इति खलु आहुः यत् अरण्योः समारूढ इति सम् आरूढः नश्येत् उदिति अस्य अग्निः सीदेत् पुनराधेय इति पुनः आधेयः स्यात् इति याते अग्ने यज्ञया तनूः तया एति इहि एति रोह इति आत्मन् समारोहयत इति सम् आरोहयते यजमानः वै अग्नेः योनिः स्वायाम् एव एनं योन्याम् समारोहयत इति सम् आरोहयते त्वम् अग्ने बृहत् वयः दधासि देवादाशुषे कविः गृहपतिरिति गृहपतिः युवा हव्यवाडिति हव्यवाट् अग्निः अजरः पिता नः विभुरिति विभुः विभावेति विभावा सुदृशीक इति सुदृशीकः अस्मे इति सुगार्हपत्या इति सुगार्हपत्याः समिति इषः दितिः अस्मद्रियगित्यस्माद्रियक् समिति मिमिः श्रवागुंसि त्वं च सोमा नः वशः जीवातुं न परामहे प्रियस्तोत्र इति प्रिया स्तोत्रः वनस्पतिः ब्रह्मा देवानां पदवीरिति पदवीः कवीनां ऋषिः विप्राणां महिषः मृगाणां श्येनः गृध्राणां स्वधितिरिति स्वधितिः वनानां सोमः पवित्रम् अतीति एति रेभन् एति विश्वदेवमिति विश्वदेवम् सत्पतिमिति सत्पतिं सूक्तैरिति सूक्तैः अद्य वृणीमहे सत्यसवमिति सत्यसवं सवितारम् एति सत्येन रजसा वर्तमानः निवेशयन्निति निवेशयन् अमृतं मर्त्यं च हिरण्यजेन सविता रथेन एति देवः याति भुवना विपश्यन्निति विपश्यन् यथा नः अदितिः करत् पश्वे नृभ्य इति नृभ्यः यथा गवे यथा तोकाय रुद्रियं मा नः तोके तनये मा नः आयुषि मा नः गोषु मा नः अश्वेषु रीरिषः वीरान् मा नः रुद्र भामितः वधिः हविष्मन्तः नमसा विधेमा ते उदप्रुत इत्युदप्रुतः नापयः रक्षमाणाः वापदतः अभ्रियस्य इव घोषाः गिरिभ्रज इति गिरिभ्रजः न ऊर्मयः मदन्तः बृहस्पतिम् अभीति अर्काः अनावन् हगुंसैः इव सखिभिरिति सखिभिः वावदद्भिरिति वावदत्भिः अश्मन्मयानीत्यश्मन्मयानि नहनाव्यस्यन्निति वि अस्यन् बृहस्पतिः अभिकनिक्रददित्यभिकनिक्रदत् गाः उता प्रेति अस्तौत्
उदिति च विद्वान् अगायत् एति इन्द्र सानसिं रयिं स जित्वा नमिति स जित्वानं सदा सहमिति सदा सहं परिशिष्टम् ऊतये भर प्रेति ससाहिषे पुरुहूतेति पुरुहूता शत्रून् ज्येष्ठः ते शुष्मः इह रातिः अस्तु इन्द्र एति भर दक्षिणेन वसूनि पतिः सिन्धूनाम् असि रेवतीनां त्वं सुतस्य पीतये सद्यः वृद्धः अजायथः इन्द्राज्यैष्ठ्याय सुक्रतो इति सुक्रतो भुवः त्वम् इन्द्र ब्रह्मणा महान् भुवः विश्वेषु सवनेषु यज्ञयः भुवः नृन् च्यौत्नः विश्वस्मिन् भरे ज्येष्ठः च मन्त्रः विश्वचर्षण इति विश्वचर्षणे मित्रस्य चर्षणि धृत इति चर्षणि धृतः श्रवः देवस्य सानसिं सत्यं चित्रश्रवस्तममिति चित्रश्रवः तमं मित्रः जनान् यातयति प्रजानन्निति प्रजानन् मित्रः दाधार पृथिवीम् उताद्यां मित्रः कृष्टिः अनिमिषेत्यनिमिष अभीति चष्टे सत्याय हव्यं घृतवदिति घृतवत् विधेम प्रेति सह मित्रमर्तः अस्तु प्रयस्वान् यः ते आदित्य शिक्षति व्रतेन न हन्यते न जीयते त्वोतः न एनम् अगम्हः अश्नोति अन्तितः न दूरात् यत् चित् हि ते विषः यथा प्रेति देवा वरुण व्रतं मिनीमसि द्यविद्यवीति द्यवि यत् किं च इदं वरुण दैव्ये जने अभिद्रोहमित्यभिद्रोहं मनुष्याः चरामसि अचित्ति यत् तव धर्मायुयोऽपि मा धर्मायुयोऽपि मा नः तस्मात् एन सह देवारीरिषः कितवासः यत् रिरिपुः न दिवि यत् वा घ सत्यम् उत यत् न विद्मा सर्वातापीति स्या शिथिरा इव देव अथ ते श्यामा वरुण प्रियासः ॐ पूर्णा पश्चात् उत पूर्णा पुरस्तात् उदिति मध्यतः पौर्णमासीति पौर्णमासी जिगाय तस्यां देवाः अधीति संवसन्त इति संवसन्तः उत्तम इत्युत तमे नाके इह मादयन्तां यत् ते देवाः अदधुः भागधेयमिति भागधेयम् अमावास्य इत्यमावास्ये संवसन्त इति संवसन्तः महित्वेति महित्वा सा नः यज्ञं पिप्रिहि विश्ववार इति विश्ववारे रयिं नः धेहि सुभग इति सुभगे सुवीरमिति सुवीरं निवेशनीति निवेशनी संगमनीति संगमनी वसूनां विश्वारूपाणि वसूनि आवेशयन्तीत्यावेशयन्ती सहस्रपोषमिति सहस्रपोषं सुभगेति सुभगा रराना सा नः एति गन् वर्चसा संविधानेति संविधाना अग्निशोमा विद्यग्नि सोमौ प्रथमौ वीर्येण वसून् रुद्रान् आदित्यान् इह जिन्वतं माध्यं हि पौर्णमासमिति पौर्णमासं जुषेथां ब्रह्मणा वृद्धौ सुकृतेनेति सुकृतेन सातौ अथ अस्मभ्यमित्यस्माभ्यं सह वीरामिति सह वीरा अम्रयिं नीति यच्छतम् आदित्याः च अंगिरसः च अग्नीन् एति अदधत ते दर्शपूर्णमासाविति दर्शपूर्णमासौ प्रेति ऐप्सन् तेषाम् अंगिरसां निरुक्तमिति निः उक्तं हविः आसीत् अथ आदित्याः एतौ होमौ अपश्यन् तौ अजुहवुः ततः वै ते दर्शपूर्णमासाविति दर्शपूर्णमासौ
पूर्वे एति अलभन्त दर्श पूर्णमासाविति दर्श पूर्णमासौ आलभमान इत्या आलभमानः एतौ होमौ पुरस्तात् जुहुयात् साक्षादिति साक्षात् एव दर्श पूर्णमासाविति दर्श पूर्णमासौ एति लभते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः तु वै दर्श पूर्णमासाविति दर्श पूर्णमासौ एति लभेत यः एनयोः अनुलोममित्यनुलोमं च प्रतिलोममिति प्रतिलोमं च विद्यात् इति अमावास्याय इत्यमावास्यायाः ऊर्ध्वं तत् अनुलोममित्यनुलोमं पौर्णमास्या इति पौर्णमास्यै प्रतीचीनं तत् प्रतिलोममिति प्रतिलोमं यत् पौर्णमासीमिति पौर्णमासीं पूर्वम् आलभेतेत्या आलभेत प्रतिलोममिति प्रतिलोमम् एनौ एति लभेत अमुम् अपक्षीयमाणमित्यपक्षीयमाणम् अनु अपेति क्षीयेत सारस्वतौ होमौ पुरस्तात् जुहुयात् अमावास्येत्यमावास्या वै सरस्वती अनुलोममित्यनुलोमम् एव एनौ एति लभते अमुम् आप्यायमानमित्याप्यायमानम् अनु एति प्यायते आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालम् पुरस्तात् नृतिमपेत् सरस्वत्यै चरुम् सरस्वते द्वादशकपालमिति द्वादशकपालम् यत् आग्नेयः भवति अग्निः वै यज्ञमुखमिति यज्ञमुखं यज्ञमुखमिति यज्ञमुखम् एव ऋद्धिं पुरस्तात् धत्ते यत् वैष्णवः भवति यज्ञः वै विष्णुः यज्ञम् एव आरभ्येत्य आरभ्य प्रेति तनुते सरस्वत्यै चरुः भवति सरस्वते द्वादशकपाल इति द्वादशकपालः अमावास्येत्यमावास्या वै सरस्वती पूर्णमास इति पूर्णमासः सरस्वान् तौ एव साक्षादिति साक्षात् एति रभते रुध्नोति आभ्याम् द्वादशकपाल इति द्वादशकपालः सरस्वते भवति मिथुनत्वायेति मिथुनात्वाय प्रजात्या इति प्राजात्यै मिथुनौ गावौ दक्षिणा समृद्ध्या इति समृद्ध्यै ऋषयः वै इन्द्रं प्रत्यक्षमिति प्रति अक्षं न अपश्यन् तं वसिष्ठः प्रत्यक्षमिति प्रति अक्षम् अपश्यत् सः अब्रवीत् ब्राह्मणं ते वक्ष्यामि यथा त्वत्पुरोहिता इति त्वत् पुरोहिताः प्रजा इति प्राजाः प्रजनिष्यन्त इति प्रजनिष्यन्ते अथ मा इतरेभ्यः ऋषिभ्य इत्यऋषिभ्यः मा प्रेति वोचः इति तस्मै एतान् स्तोमभागान् इति स्तोमभागान् अब्रवीत् ततः वसिष्ठपुरोहिता इति वसिष्ठपुरोहिताः प्रजा इति प्राजाः प्रेति अजायन्त तस्मात् वासिष्ठः ब्रह्माकार्यः प्रेति एव जायते रश्मिः असीक्षया यात्वा अक्षयं जिन्वा इति आह देवाः वै क्षयः देवेभ्यः एव यज्ञं प्रेति आह प्रेतिरिति प्र इतिः असि धर्मा यात्वा धर्मं जिन्वा इति आह मनुष्या आह वै धर्मः मनुष्येभ्यः एव यज्ञं प्रेति आह अन्वितिरित्यनु इतिः असि दिवे त्वा दिवं जिन्वा इति आह एभ्यः एव लोकेभ्यः यज्ञं प्रेति आह विष्टम्भ इति विस्तम्भः असि वृष्ट्यै त्वा वृष्टिं जिन्वा इति आह वृष्टिम् एव अवेति रुन्धे प्रवेति वा असि अनुवेत्यनु वा असि इति आह मिथुनत्वायेति मिथुनात्वाय उशिक असि वसुभ्य इति वसुभ्यः त्वा वसून् जिन्वा इति आह
अष्टौ वसवः एकादश रुद्राः द्वादश आदित्याः एतावन्तः वै देवाः तेभ्यः एव यज्ञं प्रेति आह ओजः असि पितृभ्य इति पितृभ्यः त्वा पितॄन् चिन्वा इति आह देवान् एव पितॄन् अनुसमिति तनोति तन्तुः असि प्रजाभ्य इति प्रजाभ्यः त्वा प्रजा इति प्रजाः जिन्वा इति आह पितॄन् एव प्रजा इति प्रजाः अनुसमिति तनोति पृतनाशात् असि पशुभ्य इति पशुभ्यः त्वा पशून् जिन्वा इति आह प्रजा इति प्रजाः एव पशून् अनुसमिति तनोति रेवत् असि ओषधीभ्य इत्योषधीभ्यः त्वा ओषधीः जिन्वा इति आह ओषधीषु एव पशून् प्रतीति स्थापयति अभिजिजित्यभिजित् असि युक्तग्रावेति युक्ताग्रावा इन्द्राया त्वा इन्द्रं जिन्वा इति आह अभिजित्या इत्यभिजित्यै अधिपतिरित्यधिपतिः असि प्राणायेति प्राणाय त्वा प्राणमिति प्राणं जिन्वा इति आह प्रजास्विति प्राजासु एव प्राणानिति प्राणान् दधाति त्रिवृतिति त्रिवृत् असि प्रवृतिति प्रवृत् असि इति आह मिथुनत्वायेति मिथुनात्वाय संरोह इति संरोहः असि निरोह इति निरोहः असि इति आह प्रजा अत्या इति प्राजात्यै वसुगः असि प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोपसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभात् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्गिस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।